मोजिल्ला फायरफॉक्स मध्ये बुकमार्क्स इत्यस्य ऑर्गनाइज करणं तथा प्रिंट करणम् इति विषयस्य पाठे अस्मिन् भवद्भ्यः स्वागतम्। अस्मिन् पाठे वयं बुकमार्क्स विषये पठामः। तेन समं बुकमार्क्स इत्यस्य ऑर्गनाइज करणं, फायरफॉक्स पृष्ठस्य योजनं, प्रिव्यू तथा प्रिंट इति विचारान् अपि ज्ञास्यामः। अत्र वयम् उबुन्तु 10.4 मध्ये फायरफॉक्स 7.0 आवृत्तिम् उपयुञ्जानाः स्मः। वयमिदानीं फायरफॉक्स ब्राउजर उद्घाटयामः। उत्सर्गेण याहू होम पेज उद्घाटितं भवति। भवतां तदा उपयुज्यमानपृष्ठं प्रति नेविगेट भवितुं बुकमार्क्स इत्येते सहकारिणः भवन्ति। पुरातनपृष्ठे वयं बुकमार्क्स विषये किञ्चित् पठितवन्तः। तत्र वयं जीमेल इति बुकमार्क्स अपि कृतवन्तः। जीमेल बुकमार्क्स उद्घाटयितुम् एतस्य उपरि नुदामः। तदा भवन्तः जीमेल होम पेज प्रति गच्छन्ति। अड्रेस बार मध्ये जीमेल सङ्केतस्य दक्षिणपार्श्वे हरिद्रावर्णयुक्तं नक्षत्रचिह्नं दृष्टवन्तो वा? तत्र चिह्नम् इदं सैट् बुकमार्क कृतं वर्तते इति सूचयति। बुकमार्क्स इत्यस्य नाम परिवर्तयितुं तथा तम् अन्यस्मिन् फोल्डर मध्ये संस्थापयितुमपि नक्षत्रम् उपयोक्तुं शक्यते। वयमिदानीं जीमेल इत्यस्य नाम माई जीमेल पेज इति परिवर्तयामः तथा तं माई बुकमार्क्स इति नूतनं फोल्डर मध्ये संस्थापयामः। अड्रेस बार मध्ये हरिद्रावर्णयुक्तं नक्षत्रं नुदामः। एडिट दिस् बुकमार्क्स इति संवादपेटिका दृग्गोचरी भवति। नाम्नः स्थाने माई जीमेल पेज इति लिखन्तु। फोल्डर मध्ये नुत्वा अधः आगच्छन्तु। चूसे इत्यस्य चयनं कुर्वन्तु। बुकमार्क्स मेन्यू इत्यस्य चयनं कुर्वन्तु तथा न्यू फोल्डर इति कुड्मं नुदन्तु। न्यू फोल्डर आगतं भवति। अस्य फोल्डर नाम माई बुकमार्क्स इति परिवर्तयन्तु। टैग्स मध्ये इमेल इति टङ्कयन्तु। टैग इत्येते बुकमार्क्स इत्येतान् विभागकरणे सहकारिणः भवन्ति। बुकमार्क्स इत्यनेन समम् अनेके टैग अपि भवन्तः योजयितुमर्हन्ति। उदाहरणार्थम् एकं शॉपिंग सैट् भवन्तः बुकमार्क कुर्वन्ति चेत् तत्र गिफ्ट्स्, बुक्स् अथवा टॉयस् इति पदद्वारा टैग कर्तुं शक्यते। डन् इति कुड्मं नुदन्तु। पृष्ठं बुकमार्क कर्तुं पर्यायेण कंट्रोल तथा D कुड्मं नोदितुं शक्यते। मेन्यू बार मध्ये बुकमार्क्स उपरि नुदन्तु। बुकमार्क्स मेन्यू मध्ये माई बुकमार्क्स इति फोल्डर गोचरं भवति। फोल्डर इत्यस्य उपरि कर्सर आनयन्तु। माई जीमेल पेज इति बुकमार्क अत्र सेव् वर्तते। इदानीम् अड्रेस बार मध्ये ईमेल इति टैग टङ्कयन्तु। माई जीमेल पेज इत्येतत् सैट् पट्टिकायाः प्रथमचयनरूपेण गोचरीभवनं पश्यन्तु। वयमिदानीं बुकमार्क्स इत्यस्य नाम परिवर्तितवन्तः। ततः परम् अन्यत् फोल्डर मध्ये सेव् कृतवन्तः तथा टैग इत्यस्य उपयोगपुरस्सरं तम् अन्विष्टवन्तः। इदानीं www.google.com इति वेबसाइट एकं बुकमार्क कुर्मः। अड्रेस बार मध्ये अड्रेस चिन्वन्तु अनन्तरं डिलीट कुर्वन्तु। इदानीं www.google.com इति टङ्कयन्तु। एंटर कुड्मं नुदन्तु। इदानीम् अड्रेस बार इत्यस्य दक्षिणपार्श्वे विद्यमानं नक्षत्रचिह्नस्य उपरि नुदन्तु। गूगल वेबसाइट बुकमार्क कृतं भवति। एवमेव इतोपि 4 सैट् बुकमार्क कुर्मः। स्पोकन ट्यूटोरियल, याहू, फायरफॉक्स add-ons तथा उबुन्तु। पश्यन्तु, बुकमार्क इत्येतान् वयं फोल्डर प्रति सेव् न कृतवन्तः। अस्माभिः रचितं बुकमार्क इत्येतं कथं डिलीट कर्तुं शक्यते? एडिट दिस् बुकमार्क इति संवादपेटिकायां रिमूव बुकमार्क इति कुड्मं भवन्तः एतावता एव दृष्टवन्तः स्युः। वयमिदानीं www.google.com इत्येतस्य बुकमार्क डिलीट कुर्मः। अड्रेस बार मध्ये www.google.com इति टाइप कुर्वन्तु अनन्तरं हरिद्रानक्षत्रं नुदन्तु। एडिट दिस् बुकमार्क इति संवादपेटिकायां रिमूव बुकमार्क इति कुड्मं नुदन्तु। मेन्यू बार मध्ये बुकमार्क्स तथा माई बुकमार्क्स इति कुड्मस्य उपरि नुदन्तु। इतः परं गूगल बुकमार्क मेन्यू मध्ये नैव गोचरं भवति। भवन्तः कृतं बुकमार्क इत्येतं कथम् उपयुञ्जन्ते? बुकमार्क इत्येतम् अनेकविधया उपयोक्तुं शक्यते। बुकमार्क इत्येतम् उपयोक्तुम् अतिसरलः मार्गः नाम तस्य नाम अड्रेस बार मध्ये लेखनम्। अड्रेस बार मध्ये नुदामः। दृश्यमानं सङ्केतं चित्वा डिलीट कुर्मः। इदानीं तत्र G इति टङ्कयन्तु। G इति अक्षरात् आरभ्यमानानां वेबसाइट इत्येतेषां पट्टिकायाः गोचरीभवनं पश्यन्तु। एते भवद्भिः बुकमार्क कृतम् अथवा टैग कृतम् अथवा पूर्वं दृष्टमेव सैट् भवन्ति।
लाइब्रेरी विंडो मध्ये बुकमार्क इत्येतान् द्रष्टुं शक्यते तथैव योजयितुमपि शक्यते। मेन्यू बार मध्ये बुकमार्क्स् इत्यत्र नुदन्तु अनन्तरं शो आल बुकमार्क्स् इति चिन्वन्तु। लाइब्रेरी इति विंडो उद्घाटितं भवति। भवद्भिः कृतानि सर्वाणि बुकमार्क इत्येतानि उत्सर्गेण अनसॉर्टेड बुकमार्क्स् इति फोल्डर मध्ये सेव् भवन्ति। याहू, स्पोकेन ट्यूटोरियल, उबुन्तु तथा फायरफॉक्स add-ons इति बुकमार्क्स् पट्टिकायां विद्यमानं पश्यन्तु। बुकमार्क मेन्यू प्रति याहू इंडिया इति बुकमार्क एकं योजनीयमिति चिन्तयामः। आदौ लाइब्रेरी विंडो इत्येतं स्क्रीन इत्यस्य मध्यभागं प्रति आनयामः। इदानीं वयं मेन्यू बार तथा ऑप्शन इत्येतान् स्पष्टरूपेण द्रष्टुं शक्नुमः। अनसॉर्टेड बुकमार्क्स् इति फोल्डर मध्ये याहू इति बुकमार्क चिन्वन्तु। मौस् इत्यस्य वामनोदनं गृहीत्वैव याहू इति बुकमार्क इत्येतं मेन्यू पर्यन्तम् आनयन्तु। कर्सर बुकमार्क मेन्यू उपरि एव अस्ति इति निश्चयं कुर्वन्तु। बुकमार्क मेन्यू विस्तृतं भवति। मेन्यू इत्यस्य उपरि मौस् पायिण्टर् स्थापयन्तु। मौस् कुड्मं त्यजन्तु। इदानीं बुकमार्क मेन्यू उपरि नुदन्तु। याहू बुकमार्क इदानीं बुकमार्क मेन्यू मध्ये गोचरं भवति। लाइब्रेरी विंडो इत्यस्मात् साक्षात् बुकमार्क इत्येतम् उद्घाटयितुं तस्य उपरि द्विवारं नुदन्तु। वयमिदानीं लाइब्रेरी विंडो इत्येतत् पिधानं कुर्मः। फायरफॉक्स बुकमार्क इत्येतं योजयितुमपि अवकाशं प्रददाति। इदानीं बुकमार्क इत्येतान् नामानुसारं योजयामः। मेन्यू बार मध्ये व्यू उपरि नुदन्तु अनन्तरं साइड बार इत्येतं चिन्वन्तु तथा बुकमार्क्स् इत्यत्र नुदन्तु। वामपार्श्वे बुकमार्क्स् इति साइड बार उद्घाटितं भवति। google.com इत्येतं पुनः बुकमार्क कुर्मः। बुकमार्क्स् इति साइड बार मध्ये अनसॉर्टेड बुकमार्क्स् इति फोल्डर चिन्वन्तु। तस्य उपरि दक्षिणनोदनं कुर्वन्तु। सॉर्ट बाय नेम इत्येतं चिन्वन्तु। बुकमार्क्स् इत्येते नाम्नः आधारेण योजितं भवति। भवताम् आवश्यकतानुसारमपि बुकमार्क्स् इत्येतं योजयितुं शक्यते। बुकमार्क्स् साइड बार मध्ये बुकमार्क्स् मेन्यू इति फोल्डर नुदन्तु अनन्तरं अनसॉर्टेड बुकमार्क्स् इति फोल्डर उपरि नुदन्तु। मौस् इत्येतं स्पोकेन ट्यूटोरियल इति बुकमार्क उपरि आनयन्तु। इदानीं मौस् इत्यस्य वामकुड्मं गृहीत्वा बुकमार्क इत्येतं बुकमार्क साइड बार इत्यत्र उबुन्तु एंड फ्री सॉफ्टवेयर इति फोल्डर प्रति कर्षयन् आनयन्तु। मौस् कुड्मं त्यजन्तु। इदं बुकमार्क उबुन्तु एंड फ्री सॉफ्टवेयर इति फोल्डर प्रति आगतं भवति। बुकमार्क साइड बार मध्ये भवद्भिः कृतं परिवर्तनं बुकमार्क्स् मेन्यू मध्ये अपि गोचरं भवति। भवन्तः बुकमार्क इत्येतान् स्वयंचालिततया अपि योजयितुं शक्नुवन्ति। मेन्यू बार मध्ये बुकमार्क्स् इत्यस्य उपरि नुदन्तु। शो आल बुकमार्क्स् इत्येतं चिन्वन्तु। लाइब्रेरी विंडो इत्यस्य वामपार्श्वे तद् गोचरं भवति। अनसॉर्टेड बुकमार्क्स् इत्येतं चिन्वन्तु। इदानीं व्यूस् उपरि नुदन्तु अनन्तरं सॉर्ट तथा सॉर्ट बाय एडेड इत्यत्र नुदन्तु। एड्रेस इत्येते यस्मिन् क्रमे योजिताः तस्मिन् क्रमेण एव योजिताः भवन्ति। क्लोज़ कुड्मं नुदन्तु। अन्तिमरूपेण अस्य वेब पेज इत्यस्य प्रिंट करणं कथम् इति ज्ञास्यामः। आदौ वेब पेज इत्येतं प्रिंट कृते सेटअप कुर्मः। फायरफॉक्स मेन्यू बार इत्यत्र फाइल इति नुदन्तु तथा पेज सेटअप इति चिन्वन्तु। पेज सेटअप इति संवादपेटिका गोचरं भवति। पृष्ठस्य मानं A4 इति चिन्वन्तु। ओरिएंटेशन इत्येतं पोर्ट्रेट इति चिन्वन्तु। अप्लाई कुड्मं नुदन्तु। सेटिंग इत्यस्य अन्वयस्य विषये ज्ञातुं फाइल उपरि नुदन्तु। ततः परं प्रिंट प्रिव्यू इत्येतं चिन्वन्तु। प्रिंट अनन्तरं पृष्ठं कथं दृश्यते तथैव अत्रापि दृश्यते। बहिः आगन्तुं क्लोज़ कुड्मं नुदन्तु। फायरफॉक्स मेन्यू बार मध्ये फाइल नोदनं कृत्वा प्रिंट इति चिन्वन्तु। प्रिंट इति संवादपेटिका स्क्रीन उपरि गोचरी भवति। जनरल टैब मध्ये जेनेरिक प्रिंटर इति चयनं वयमत्र चिनुमः। अनन्तरं रेंज मध्ये ऑल पेजेस इति चिनुमः। कॉपीज मध्ये एकम् इति चिनुमः। ऑप्शन्स टैब नुदन्तु तथा इग्नोर स्केलिंग एंड श्रिंक टू फिट पेज विड्थ इति चिन्वन्तु। प्रिंट कुड्मं नुदन्तु। प्रिंटर सम्यक्तया संरचितं चेत् इदानीमेव प्रिंट आरभ्यते। इदानीं वयं पाठस्यास्य अन्तिमघट्टे स्मः। अस्मिन् पाठे वयं बुकमार्क्स् इत्यस्य योजनाक्रमः, फायरफॉक्स पेज इत्यस्य सेट् करणप्रक्रिया, प्रिव्यू तथा प्रिंट इति विचारान् ज्ञातवन्तः। अत्र भवद्भ्यः अभ्यासः वर्तते। नूतनं मोजिल्ला फायरफॉक्स विंडो इत्येतम् उद्घाटयन्तु। नूतनं 5 सैट् प्रति गच्छन्तु। तान् सर्वान् बुकमार्क कुर्वन्तु। सर्वान् बुकमार्क इत्येतान् नूतने फोल्डर इत्यत्र सेव् कुर्वन्तु। बुकमार्क इत्येतान् अक्षरक्रमतः विरुद्धक्रमेण योजयन्तु।
अन्ते च बुक्मार्क् कृतं सैट् प्रति गच्छन्तु। वेब पेज इत्येतं प्रिंट प्रति सेटअप कुर्वन्तु तथा प्रिंट कुर्वन्तु। अधोनिर्दिष्ट लिंक मध्ये विद्यमानं चलच्चित्रं पश्यन्तु। इदं स्पोकेन ट्यूटोरियल इत्यस्य सारांशं वदति। भवतां समीपे उत्तमं बैंडविड्थ यदि नास्ति तर्हि इदम् अवचिन्वन्तु। इमं पाठमाधारीकृत्य स्पोकेन ट्यूटोरियल गणः कार्यशालां प्रचालयति। ऑनलाइन परीक्षायां ये उत्तीर्णाः भवन्ति तेभ्यः प्रमाणपत्रमपि दीयते। अधिकज्ञानार्थं contact@spoken-tutorial.org इति अन्तर्जालद्वारा सम्पर्कं कुर्वन्तु। अयं पाठः टाक् टु ए टीचर इति परियोजनायाः भागः वर्तते। इमं प्रकल्पं राष्ट्रियसाक्षरता मिशन ICT MHRD भारतसर्वकारः इति संस्था समर्थयति। अस्य विषये अधिकज्ञानार्थम् अधो विद्यमानं लिंक पश्यन्तु। http:/spoken-tutorial.org/nmeict-intro। अस्य पाठस्य अनुवादकः प्रवाचकश्च बेंगलूरुतः शशाङ्कः त्वार। सहयोगाय धन्यवादाः।